सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। त्रयोदशं दशकं तृतीयः श्लोकः। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्था मृधविधौ। पदच्छेदः। अहो आरण्यः अयं मृगः इति हसन्तं बहुतरैः दुरुक्तैः विध्यन्तं दितिसुतम् अवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधौ आधाय प्रसभम् उदयुङ्क्ताः मृधविधौ। अन्वयः। अहो अयम् आरण्यः मृगः इति हसन्तं बहुतरैः दुरुक्तैः विध्यन्तं दितिसुतम् अवज्ञाय महीं दंष्ट्राशिरसि चकितां दृष्ट्वा स्वेन महसा पयोधौ आधाय प्रसभं मृधविधौ उदयुङ्क्ताः। भगवतः समीपं प्राप्य हिरण्याक्षः भगवन्तम् अधिक्षिप्तवान्। असुरस्य दुर्वचनानि श्रुत्वा दंष्ट्राशिरसि वर्तमानायाः भूमेः भीतिरभवत्। वराहमूर्तिः असुरस्य अधिक्षेपवचांसि तिरस्कृत्य भीतां महीं प्रथमं समुद्रोपरि विन्यस्य पश्चात् असुरेण युद्धं कर्तुं सज्जो बभूव। एकैकं पदं पश्यामः। भगवद्दर्शनसमनन्तरमेव अहो अयम् आरण्यः मृगः इत्युक्त्वा हिरण्याक्षः आक्षेपं कृतवान् इत्याह। अहो आश्चर्यसूचको निपातः, कष्टसूचको वा। आरण्यः अरण्यवासी, अरण्ये भवः, आरण्यः मृगः पशुः, सूकरः इति। अत्र मृगशब्दप्रयोगः उचितः इति आचार्याः वदन्ति। यतोहि मृग्यते, अन्विष्यते इति मृगः। असुरेण हिरण्याक्षेण बहुकालं युद्धाय प्रतियोगितया अन्विष्यमाणत्वात् मृगः। अहो कष्टमेतत् अनेन मुनिना मां प्रति योद्धृत्वेन प्रदर्शितः अयम् आरण्यः मृगः इति अहं न अचिन्तयम् इति भावः। आरण्यः मृगः इति अनेन प्रकारेण आक्षिप्य हसन्तं, प्रहसन्तं, परिहसन्तं, पुनरपि बहुतरैः दुरुक्तैः विध्यन्तं, बहुतरैः बहुविधैः दुरुक्तैः दुष्टवचनैः दुष्टोक्तिभिः विध्यन्तं, प्रहरन्तं। हे अज्ञा सुराधम आसादित सूकराकृते त्वं स्वस्ति न यास्यसि इत्यादिभिः वागिषुभिः ताडयन्तं दितिसुतं, दितेः सुतं हिरण्याक्षम् असुरम् अवज्ञाय, अवधीरयन्, अधिक्षिप्य हे भगवन् त्वं सर्वैश्वर्यसम्पन्न त्वं महीं दंष्ट्राशिरसि चकितां दृष्ट्वा महीं भूमिं मह्यते पूज्यते इति मही सर्वैरपि महनीया पूजनीया, तथापि इदानीं हिरण्याक्षस्य पीडाम् अनुभवन्तीम् इति सूचयितुं मही शब्दस्य प्रयोगः। महीं दंष्ट्राशिरसि, दंष्ट्रायाः शिरसि, दंष्ट्राग्रे वर्तमानां महीं चकितां दृष्ट्वा, भीतां दृष्ट्वा, दुःस्थां दृष्ट्वा मत्प्रियस्य भगवतः अनेन असुरेण सह युद्धे सति अहं प्रलयजले निमज्जेयम् इति विचिन्त्य भीताम्। असुरेण सह वराहमूर्तेः युद्धं भवति चेत् दंष्ट्राग्रे वर्तमानायाः मम पतनं भवेदिति भीतां चकितां महीं दृष्ट्वा विलोक्य स्वेन महसा, आत्मीयेन महसा भगवान् अनन्यसाधारणेन योगैश्वर्येण तां पयोधौ समुद्रे आधाय न्यस्य, प्रलयजले
अवनिमज्जनं वारयितुं पुनः सर्वेषां चराचराणां रक्षणार्थं च अगाधस्य सिन्धुजलस्य उपरि महीं संस्थाप्य तस्यां स्ववीर्यम् आधाय इत्यर्थः। आधाय प्रसभं झटिति मृधविधौ युद्धकर्मणि युद्धम् आयोधनं जन्यं प्रधनं प्रविदारणं मृधम् इति बहूनि नामानि कोशे सन्ति। मृधविधौ युद्धकर्मणि त्वम् उदयुङ्क्ताः त्वं वराहमूर्तिः सन्नाहं कृतवान् युद्धार्थम् उद्युक्तवान्। उत्पूर्वकात् युजिर् योगे इत्यस्मात् धातोः आत्मनेपदे लङ्लकारे मध्यमपुरुष एकवचनं रूपम्। असुरः बहुधा प्रकोपनं कृतवान् तथापि भगवान् झटिति युद्धार्थं न गतवान् इति ज्ञातव्यम्। आदौ योग्यस्थाने अवनीं संस्थाप्य एव युद्धार्थं सज्जो अभवत्। प्रकोपनेन सहसा किमपि न कुर्यात् इति पाठः। भागवते तृतीये स्कन्धे 18 अध्याये अयं प्रसङ्गः मैत्रेयमहर्षिणा कथितः। संक्षेपेण पश्यामः। सः दुर्मदः हिरण्याक्षः हरेः वासस्थानं नारदात् ज्ञात्वा सत्वरं रसातलं प्रविष्टवान्। हिरण्याक्षः तत्र रसातले दंष्ट्राग्रेण अवनीम् ऊर्ध्वं नयन्तं पर्वतसदृशं पुनः अरुणरुचा नेत्रेण स्वरुचं मुष्णन्तं चौरयन्तम् अभिजितं हरिं ददर्श। जहास चायं वनगोचरो मृगः। अहो अयं वनगोचरः मृगः इत्युक्त्वा उपहसितवान्। शत्रोः दुष्टवचनैः पीड्यमानः सः वराहमूर्तिः दंष्ट्राग्रस्थां भूमिं भीताम् उपलक्ष्य जलमध्यात् बहिरागतवान्। वराहमूर्तिः सलिलस्य उपरि योग्यस्थाने भूमिं विन्यस्य तस्यां स्वसत्त्वं स्वशक्तिं निक्षिप्तवान्। अग्रे भगवानुवाच हे अभद्र वयं वनगोचराः मृगाः सत्यं परन्तु युष्मद्विधान् ग्रामसिंहान् शुनकान् मृगये इत्यादिभिः वचोभिः भगवतापि सः अधिक्षिप्तः। अहो अयम् आरण्यः मृगः इति प्रहसन्तम् अथ बहुविधैः दुरुक्तैः निन्दन्तं तं हिरण्याक्षम् अवधीरयन् भगवान् भूमिं स्वदंष्ट्राशिरसि वर्तमानां भीताम् अवलोक्य स्वयोगबलेन सलिलस्य गोचरे उपरि भागे स्थापयित्वा झटिति युद्धाय सन्नद्धः अभूत्। अहो आरण्योय मृग इति हसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्था मृधविधौ। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।